Subscribe. अस्मिन् दिने उपवासेन जीवने सुखं शान्तिः सफलता समृद्धि च भवति। प्रदोषस्य अर्थः अन्धकारस्य निष्कासनम्। अस्मिन् वर्षे कार्तिकमासस्य अन्तिमः प्रदोषव्रतः नवम्बर् मासे आचर्यते इति विश्वासः अस्ति। यद् एतस्य उपवासस्य पालनेन साधकस्य सर्वे क्लेशाः गच्छन्ति। अतः अद्य वयं तस्मात् बद्धाः महत्त्वपूर्णाः विषयाः ज्ञास्यामः। प्रदोषव्रतस्य शुभसमयः हिन्दूपञ्चाङ्गानुसारं कार्तिकशुक्लत्रयोदशी 1 नवम्बर् दिनाङ्के अपराह्णे 1:01 आरभ्यते। यदा तु 14 नवम्बर् दिनाङ्के प्रातः 3:43 नववादने